శ్రీ సరస్వతీ స్తోత్రం పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి. ఆరూఢా శ్వేతహంసే భ్రమతి చ గగనే దక్షిణే చ అక్షసూత్రం వామే హస్తే చ దివ్యాంబరకనకమయం పుస్తకం జ్ఞానగమ్య. सा वीणां वादयन्ती स्वकरकरजपैः शास्त्रविज्ञानशब्दैः क्रीडन्ती दिव्यरूपा करकमलधरा भारती सुप्रसन्ना. करकमलधरा भारती सुप्रसन्ना. श्वेतपद्मासना देवी श्वेतगन्धानुलेपना. अर्चिता मुनिभिः सर्वैः ऋषिभिः स्तूयते सदा. एवं ध्यात्वा सदा देवीं वाञ्छितं लभते नरः. शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यन्धकारापहां. हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां. वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्. या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता. सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा. ह्रीं ह्रीं हृद्यैकबीजे शिशिरुचिकमले कल्पविस्पष्टशोभे. भव्ये भव्यानुकूले कुमतिवनदवे विश्ववन्द्याङ्घ्रिपद्मे. पद्मे पद्मोपविष्टे प्रणतजनमनोमोद सम्पादयित्री. प्रोत्फुल्लज्ञानकूटे हरिनिजदयिते देवी संसारसारे. ऐं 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 दृष्टमन्त्रे कमलभवमुखाम्भोज भूतस्वरूपे. रूपारूपप्रकाशे सकलगुणमये निर्गुणे निर्विकारे. न स्थूले नैव सूक्ष्मेऽप्यविदित विभवेनापि विज्ञानतत्त्वे. विश्वे विश्वान्तरात्मे सुरवरनमिते निष्कळे नित्यशुद्धे. ह्रीं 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 जात्युपतुष्टे हिमरुचिमुकुटे वल्लकी विग्रहस्ते. मातर्मातर्नमस्ते दह दह जडतां देहि बुद्धिं प्रशस्तां. विद्ये वेदान्तवेद्ये परिणतपठिते मोक्षते मुक्तिमार्गे. मार्गातीतस्वरूपे भव मम
मार्गातीतस्वरूपे भव मम वरदा शारदे शुभ्रहारे धीं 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 धारणाख्ये धृतिमति नतिभिः रामभिः कीर्तनीये नित्ये अनित्ये निमित्ते मुनिगणनमिते नूतने वै पुराणे पुण्ये पुण्यप्रवाहे हरिहरनमिते नित्यशुद्धे सुवर्णे मातर्मात्रार्थतत्त्वे मतिदे माधव प्रीतिमोदे ह्रूं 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 स्वस्वरूपे दह दुरितं पुस्तकव्यग्रहस्ते सन्तुष्टाकारचित्ते स्मितमुखि सुभगे जृम्भिणि स्तम्भविद्ये मोहे मुग्धप्रवाहे कुरु मम विमतिध्वान्तविध्वंसमीडे गीर्गर्वाक् भारति त्वं कविवररसना सिद्धिदे सिद्धिसाध्ये स्तौमि त्वां च वन्दे मम खलु रसनां नो कदाचित्यजेधा मामे बुद्धिर्विरुद्धा भवतु न च मनो देवि मे यातु पापम् मामे दुःखं कदाचित् क्वचिदपि विषयेभ्यस्तु मे नाकुलत्वम् शास्त्रे वादे कवित्वे प्रसरतु मम धीर्मास्तु कुण्ठा कदापि इत्येतैः श्लोकमुख्यैः प्रतिदिनमुषसि स्तौति यो भक्तिनम्रो वाणी वाचस्पतेरप्यविदितविभवो वाक्पटु पृष्ठकण्ठः सस्यादिष्टाद्यर्थलाभैः सुतमिव सततं पातितं सा च देवी सौभाग्यं तस्य लोके प्रभवति कविता विघ्नमस्तं व्रजाति निर्विघ्नं तस्य विद्या प्रभवति सततं च अश्रुतग्रन्थबोधः कीर्तिः त्रैलोक्यमध्ये निवसति वदने शारदा तस्य साक्षात् दीर्घायुर्लोकपूज्यः सकलगुणनिधिः सन्ततं राजमान्यो वाग्देव्याः सम्प्रसादात्री जगति वाग्देव्याः सम्प्रसादात्रिजगति विजयी जायते सत्सभासु ब्रह्मचारी व्रती मौनी त्रयोदश्यां निरामिषः सारस्वतो जनः पाठात् सकृतिष्टार्थलाभवान् पक्षद्वये त्रयोदश्याम् एकविंशतिसङ्ख्यया अविच्छिन्नः पठेत् धीमां ध्यात्वा देवीं सरस्वतीं सर्वपापविनिर्मुक्तः सुभगो लोकविसृतः वाञ्छितं फलमाप्नोति लोकेऽस्मिन् मात्र संशयः ब्रह्मणेति स्वयं प्रोक्तं सरस्वत्याः स्तवं शुभं प्रयत्नेन पठे नित्यं सोऽमृतत्वाय कल्पते सोऽमृतत्वाय कल्पते।